जयस्तरंसुते कंसत विष्णु सुंदरस्तंते का तथा पंचदेवता मंत्रासनो विष्णुनं भवे तौतस्तां कृतं दधावते सन्तु भूतागणाः सर्पतिमे विभागभूतो नाम ग्रीडीनि पूजा कर्म समाचते अपसन्तु ते भूता ते भूतं सन्तु शिवाङ्गायाः ततं समनं कृतं तथा प्रणं अर्घ्यं जलं चन्नमं गन्धपुष्पाच्यतां त्वं जपे एतं ओं धेनुमुद्रवसैतं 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 त्रासनमन्त्रसंविष्टोषिः सुत्वैतं श्रीबालिङ्गेश्वरदेवाय आसनविनि जं ह्रीङ्गधासक्तं कपेद प्रसिद्धया पवित्रमासनं कुरु वसिनेमाग्रवाचस्य परिसायिनि स्थानपदार्थं तवन्दे गुरुवाय नमः मम गुरुभ्यः पत्वं गुरुवाय नमः परमेश्वर गुरुं दक्षिणस्य गणसाय नमः अर्जुनाय नमः विष्णुतः परगम्यनं परगम्यनं उपलपङ्करसुधीः कुर्जातं ॐ पुष्पस्नायु इति अर्धो मध्य उदयकुंकाय नमः मुद्राय नमः जन्मवृणाय नमः अनुताय नमः विचारं सुनि प्रणुदालमलाखाय नमः मंगलपुष्पं कुशदेवानां ओम अमंत्रं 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 जपंगाभ्यगं धराता सिद्धे मंत्रणाहं ओम पुष्पं वेदं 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 दीर्घ संस्कारं जलनाकानि जागभ्यं पूजापुरं गतसिंचितावाहनं आवाहनं संस्थितानं उपबन्धनं देनमुद्रानं अहमुद्रानं नमः शिवाय जगज्जनाय प्रभोक्तमनाय नमः शिवाय मेसंवरे आसनं सुधं रसदातं प्रदं पठितजागरोध्यानि सदा योगी नमः नमः भवे भवनाति गुरुरत्नं कामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः बलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमोदाय नमः सर्वोत्तमाय नमः मननाय नमो गंगाधरभ्यो घोरगरुद्रव्यं सदस्यभ्यो नमः स्तुत्यं प्रकृसाय विद्महे महादेवाय धीमहि तन्नो प्रचोदयात् ईशानं सर्वविद्यानं शिरां सर्वभूतानां ब्रह्माधिपति ब्रह्मणाधिपति ब्रह्मं शिवेशं सदाशिवः हरितत्तमन्त्रसी हरिकेश्वरदेवाय श्रीमस्ते मनसि पदोधान्विनि नमः शिवाय नागेश्वर